श्रीमद् वाल्मीकि रामायणं किष्किंधा कांडं सप्तमः सर्गः दौष्कुलेय निच्चराधमस्य स्थानादि नाहं वेद्यतापि यथा तथा प्रयतिष्ये यथा त्वं जानक्या मतेष्यसीति समेष्यसीति सुग्रीवेणाश्वासितो रामः सुग्रीवं प्रशंसयन् वालिवधं प्रतिजानीते एवमुक्तस्तु सुग्रीवो रामेणातेन वानरः अब्रवीत् प्राञ्जलिर्वाक्यं सभाष्पं बाष्पपा गद्गदः न जाने निलयं तस्य सर्वता पापरक्षसः सामर्थ्यं विक्रमं वापि दौष्कुलेयस्य वाकुलम् सत्यं तु प्रतिजानामि त्यज शोकमरिन्दम करिष्यामि तथा यत्नं यथा प्राप्स्यसि मैथिलीं रावणं सगणं हत्वा परितोष्यात्म पौरुषं तथास्मि कर्ता नाचिराध्यत्ता प्रीतो भविष्यसि अलं वैक्लव्यमालभ्य धैर्यमात्मगतं स्मर त्वद्विधानं न सदृशम् ईदृशं बुद्धिलाघवं मयापि व्यसनं प्राप्तं भार्या विरहजं महत् नाहमेवं हि शोचामि धैर्यं न च परित्यजे नाहं तामनुशोचामि प्राकृतो वानरोऽपि सन् महात्मा च विनीतश्च किं पुनर्धृतिमान्य मान् महान् बाष्पमापातितं धैर्यं धैर्यान् निग्रहीतुं त्वमर्हसि मर्यादां सत्त्वयुक्तानां धृतिं नोत्स्रष्टुमर्हसि व्यसने वार्तकृच्छ्रे वा भये वा जीवितान्तगे विमृशांश त्वया बुद्ध्या धृतिमान्नावसीदति बालिशस्तु नरो नित्यं वैक्लव्यं योऽनुवर्तते सज्जत्यवशशोके भाराक्रान्तेन नौर्जले एषोऽञ्जलिर्मया बद्धः प्रणयात्वां प्रसादये पौरुषं श्रयशोकस्य नान्तरं दातुमर्हसि ये शोकमनुवर्तन्ते न तेषां विद्यते सुखं तेजश्च क्षीयते तेषां न त्वं शोचितुमर्हसि शोकेनाभिप्रपन्नस्य जीविते चापि संशयः सशोकं त्यज राजेन्द्र धैर्यमाश्राय केवलं हितं वयस्य भावेन भ्रूमि नोपादिशामि चेते वयस्यतां पूजयन्मे न त्वं शोचितुमर्हसि मधुरं सान्त्वितस्तेन सुग्रीवेण स राघवः मुखमश्रुत अश्रुपरिक्लुन्नं वस्त्रान्तेन प्रमार्जयत् प्रकृतिस्थस्तु काकुत्स्थः सुग्रीववचनात् प्रभुः संपरिष्वज्य सुग्रीवमिदं वचनमब्रवीत् कर्तव्यं यद्वयस्येन स्निग्धेन च हितेन च अनुरूपं च युक्तं च कृतं सुग्रीवतत्त्वया एष च प्रकृतिस्तो अहम् अनुनीतस्त्वया सखे दुर्लभो हीदृशो बन्धुरस्मिन् काले विशेषतः किं तु यत्नस्त्वया कार्यो मैथिल्या परिमार्गणे राक्षसस्य च रौद्रस्य रावणस्य दुरात्मनः मया च यदनुष्ठेयं विश्रब्धेन तदुच्यतां वर्षास्विव च सुक्षेत्रे सर्वं सम्पद्यते तव मया च यदितं वाक्यम् अभिमानात् समीरितं तत्त्वया हरिशार्दूल त्वमित्युपदार्यताम् अनृतं नोक्तपूर्वं मेन च वक्ष्ये कदाचन एतत्ते प्रतिजानामि सत्येनैव शपाद्म्यहम्
ततः प्रहृष्ट सुग्रीवो वानरैः सचिवैः सह राघवस्य वच श्रुत्वा प्रतिज्ञातं विशेषतः एवमेकान्त संपृक्तौ ततस्तौ नरवानरौ उभावन्योन्यसदृशं सुखं दुःखमभाषताम् महानुभावस्य वचो निशम्य हरिर्नृपाणामधिपस्य तस्य कृतं सत्सेने कृतं समेने हरिवीरमुख्यस्तदा च कार्यं हृदयेन विद्वान् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे सप्ततमः सर्गः।